कृष्णचंद्र परमात्मने नमो उत्तर बुद्धनाथाय समर्पयामि नमस्कार नमस्करोमि अदारि प्रतिप्रज्वाल्य नमः संपूजिता पुष्पे देवाभिवन्दनं दार्दिकं दद्यातः स्वकर्यात्माभिचक्षुभिवन्दनं हृदये भवतु कोमलम् हस्तों प्रक्षाल्य मन्त्रपुष्पाञ्जलि ॐ जगेन जगमय जन्तदेवास्थानि धर्माणि कृतमान्यासन्न देवनां महिमानं सदन्वेत्रपूर्वे साध्याः सन्ति देवाः ॐ भगवतो भगवान् चरणयोः मन्त्रपुष्पाञ्जलिं समर्पयामि ततः प्रदक्षिणां कुर्यात् नारदं दद्यात् Om Namo
अलकेश्वर महादेव